अथ शिव संकल्प ओ यज्जाग्रत दूरम दैति दैवं तदुसुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्जे कृणवन्ति वेदतेषु धीराः यदपूर्वयक्षमन्त प्रजानां तन्मे मनः शिवसंकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरं ऋतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परि ृतेन सर्वं येन यज्जस्तायते सप्तहोता तन्मे मनः शिवसंकल्पमस्तु यस्मिन् रचः सामयजूंषि यस्मिन् प्रतिष्ठिता दधनाभावि वाराः यस्मिश्चित्तकं सर्वमूतं प्रजानाम् तन्मे मनः शिवसंकल्पमस्तु सुशारतिरश्वानि वयं मनुष्या नेनीयते भीष्मभिर्वाजिन इव हृत्प्रतिष्ठयदजिरं च विष्ठं तन्मे मनः शिवसंकल्पमस्तु इति शिवसंकल्पः।